क्रीडा अपि पुत्र भवान् एवम् सदा क्रीडति चेत् उत्तीर्णः न भविष्यति अपि न प्राप्स्यति अम्ब किमर्थम् तथा वदति अहम् केवलम् न क्रीडिष्यामि अनन्तरम् पठिष्यामि गृहसदस्याः सर्वे वदन्ति यत् अहम् सर्वदा, सर्वदा क्रीडामि किन्तु कदापि अनुत्तीर्णः न भविष्यामि भवत्याः चिन्ता मास्तु पश्यतु गतमासस्य परीक्षाफलितांशम् वत्स एतत् अङ्कपत्रम् भवतः एव वा सत्यम् अम्ब भवत्याह मयि विश्वासः नास्ति यतः सर्वदा अहम् क्रीडिष्यामि इति ननु कक्ष्यायाम् अहमेव प्रथमं स्थानं प्राप्तवान् अस्तु इतःपरम् अहम् एव अम्ब मम शिक्षकः वदति जीवने पठनमेव प्रधानम् न क्रीडा अपि तदा तदा आवश्यकी क्रीडति चेत् शक्तिवर्धनम् भविष्यति सदा मनः उल्लसितम् भविष्यति बुद्धिविकासः भविष्यति अतः क्रीडा अपि प्रधाना इति